तवाधारे मूले सह समयया परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेदाभ्याम् उदयविधिमुद्दिश्य दयया सनाधाभ्यां यज्ञे जनकजननी मज्जगदिदम् कतैर्माणिक्यत्वं गगनमणिभिस्सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुदे कीर्तयदियः सनीडे यच्छायाच्चूरणशबलं चन्द्रशकलं धनुशौनासीरं किमिति न धुनो दुध्वान्दं नः तुलिदलिदेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिगुरनिगुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्द्यस्मिन्मन्ये बलमधनवाटी विडपिना तनोदुक्षेमं नः तव वदन सौन्दर्यलहरी भरीवाहस्रोदसरणिरिव सीमन्दसरणिः वहन्दी सिन्दूरं प्रबलकबरीभारतिमिरद्युषां वृन्दैर्बन्दी कृतमिव नवीनार्क किरणम् अराळैः सौभाव्यात् परीतं ते वक्त्रं परिहसति पङ्गेरुहरुचिं दरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धो माद्यन्ति स्मरदहन चक्षुर्मधुलिहः ललाटं लावण्यद्युधि विमलमाभादि तव यत् द्वितीयं तन्मन्ये मगुडितं चन्द्रशकलम् विपर्यासन्यासाद् उभयमपि सम्भूय च मितः सुधाले परिणमधिरागाहि मकरः भ्रुवौ भुग्ने किञ्चिद् ेत्राभ्यां मधुकररुजिभ्यां धृतगुणं धनुर्मन्ये संव्येतरकरगृहीतं प्रतिपतेः प्रकोष्ठे मुष्ठौ च स्थगयदि